भगवान ब्रह्मांडनायकाय तत्वस्वरूपाय श्रीवल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामिनः अनुग्रहणार्थवीक्षण सिद्ध्यर्थेन यजमानस्य भक्तजनानां गोत्रः नामधेयः यजमानस्य कासरस्य गोत्रस्य वेंकटरमणमूर्ति शर्मनामधेयस्य परमाराणी नामधेयस्य कीर्तनामधेयस्य कार्तिक नामधेयस्य धर्मकुटुम्बस्य मुरुगोड गोत्रस्य राणी नामधेयस्य युगंधर नामधेयस्य वनया नामधेयस्य वेंकटेश्वर नामधेयस्य रागदीप्ति नामधेयस्य धर्मकुटुम्बस्य कश्यप गोत्रस्य चंद्रशेखर नामधेयस्य रघुनंदन नामधेयस्य धर्मकुटुम्बस्य सोनपुर गोत्रस्य रवींद्रनाथ नामधेयस्य श्रीलंका नामधेयस्य सहकुटुम्बस्य अस्य जमानस्य गोत्रः पवित्रबाल गोत्रस्य प्रसाद नामधेयस्य शांति नामधेयस्य जयकृष्ण नामधेयस्य नागनिकिता नामधेयस्य पूर्णसाई नामधेयस्य प्रिय सौमिका नामधेयस्य धर्मकुटुम्बस्य रुद्रसाई नामधेयस्य धर्मकुटुम्बस्य अस्य जमानस्य भाग्यगोत्रस्य राजकुमार नामधेयस्य पर्वत नामधेयस्य प्रियेश नामधेयस्य साई अखिल नामधेयस्य नितीश नामधेयस्य धर्मकुटुम्बस्य सभातलस्य सर्वभक्तस्य आयुष्याभिवृद्ध्यर्थौ అందరూ నమస్కారం చేస్తూ మమ अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य